नमस्ते प्रिय प्रेक्षकाः। अत्र श्रीमदा कल्याणवर्त्मना विरचितात् सारावली नामक ग्रन्थात् 18 अध्यायात् समुद्धृतः 18तम श्लोकः अहमत्र पठामि। अत्र पञ्चग्रह योगनिरूपणे कल्याणवर्त्मा चतुर्णां शुभग्रहाणाम् एकस्य पापग्रहस्य योगे जातः नरः कीदृशः भवति इति समर्थयति। अत्र शुभग्रहेषु सोमः सोमपुत्रः बुधः गुरुः शुक्रश्च शुभग्रहेषु अन्तर्भवन्ति। पापग्रहश्च अंगारकः कुजः भवति। अत्र योगेस्मिन् जातः नरः कीदृशः भवति इति कल्याणवर्मा इत्थं समर्थयति। साधु कल्यशरीरो विद्याधन सत्य सौख्य संपन्नः बहुमित्रो बन्धुहितो बुधेन्दु कुज जीव भृगुपुत्रैः। अतः श्लोकस्य सारांशम् अहं विशदीकरोमि। अत्र योगेस्मिन् जातः नरः कीदृशः भवति? सः साधुः भवति। साधुः इत्यस्य सज्जनः इत्यर्थः। सः सज्जनचरितयुक्तः भवति इत्यर्थः। पुनः सः कल्यशरीरश्च भवति। कल्यं शरीरं यस्य सः कल्यशरीरः, सः अरोगदृढगात्रः भवति इत्यर्थः। पुनः सः नरः विद्याधनसत्यसौख्यसम्पन्नश्च भवति। स्वयं जनः सम्पन्नः भवति। एतैः गुणैः सम्पन्नः भवति सः गुणः। सः विद्यासम्पन्नः भवति। सः विद्यया सम्पन्नः भवति इत्यर्थः। पुनः सः धनसम्पन्नः भवति। सः धनेन सम्पन्नः भवति। पुनः सः सौख्यसम्पन्नः भवति। सः सुखेन सौख्येन सम्पन्नः धन्यः भवति इत्यर्थः। पुनः सः सत्यसम्पन्नः भवति। सः सत्येन सम्पन्नः भवति। अतः एव योगेस्मिन् जातः गुणः सद्गुणैः सम्पन्नः, अतः एव समाजे पूजितश्च भवति इत्यर्थः। पुनः सः नरः बहुमित्रः भवति। बहूनि मित्राणि यस्य सः बहुमित्रः, अस्य अनेकानि सुहृदः भवन्ति इत्यर्थः। पुनः सः बन्धुहितः भवति। सः बन्धूनां हितकारी भवति। हितं करोति इति हितकारी। सः स्वबान्धवेभ्यः हिताय सर्वदा वर्तते इत्यर्थः। अत्र योगेस्मिन् जातः नरः धन्यः भवति। यतः एषः दोषः सुयोगः भवति, समीचीनयोगः भवति इत्यर्थः। धन्यवादः।